इन्द्रं वो विश्वतस्परि हवामहे जनेभ्यः इन्द्रं वो विश्वतस्परि हवामहे जनेभ्यः इन्द्रं वो विश्वतस्परि हवामहे जनेभ्यः अस्माकमस्तु केवलः अस्माकमस्तु केवलः अस्माकमस्तु केवलः इन्द्रन्नरो नेमदिता हवन्ते इन्द्रन्नरो नेमधिता हवन्ते इन्द्रन्नरो नेमधिता हवन्ते यत्पार्यां युनजते धियस्ताः यत्पार्या युनजते धियस्ताः यत्पार्या युनजते धियस्ताः इन्द्रन्नरो नेमदिता हवन्ते यत्पार्यां युनजते धियस्ताः इन्द्रन्नरो नेमधिता हवन्ते यत्पार्या युनजते धियस्ताः इन्द्रन्नरो नेमधिता हवन्ते यत्पार्या युनजते धियस्ताः शूरो नृषा शूरो नृषा शूरो नृषा ताशवसश्च कान ताशवसश्च कान ताशवसश्च कान आगोमति व्रजे आगोमतिव्रजे आगोमतिव्रजे भजात्वन्नः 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 शूरो नृषां ताशवसश्च कान आगोमति व्रजे भजात्वन्नः शूरो नृषा ताशवसश्च कान आगोमतिव्रजे भजात्वन्नः शूरो नृषा ताशवसश्च कान आगोमतिव्रजे भजात्वन्नः इन्द्रियाणि शतक्रतो इन्द्रियाणि शतक्रतो इन्द्रियाणि शतक्रतो याति जनेषु पञ्चसु याते जनेषु पञ्चसु याते जनेषु पञ्चसु इन्द्रियाणि शतक्रतो याते जनेषु पञ्चसु इन्द्रियाणि शतक्रतो याते जनेषु पञ्चसु इन्द्रियाणि शतक्रतो याते जनेषु पञ्चसु इन्द्रतानिथ आवृणे इन्द्रतानिथ आवृणे इन्द्रतानिथ आवृणे अनुतेदायि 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 मह इन्द्रियाय मह इन्द्रियाय मह इन्द्रियाय सत्राते विश्व सत्राते विश्व सत्राते विश्व मनुवृत्रहत्ये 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 अनुतेदायि मह इन्द्रियाय सत्राते विश्व मनुवृत्रहत्ये अनुतेदायि मह इन्द्रियाय सत्राते विश्वमनुवृत्रहत्ये
अनुतेदायि मह इन्द्रियाय सत्राते विश्वमनुवृत्रहत्ये अनुक्षत्रमनुसहोय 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 जत्रेन्द्र देवे जत्रेन्द्र देवे जत्रेन्द्र देवे विरणुते नृषह्ये विरणुते नृषह्ये विरणुते नृषह्ये अनुक्षत्रमनुसहोय जत्रेन्द्र देवे विरणुते नृषह्ये अनुक्षत्रमनुसहोय जत्रेन्द्र देवे विरणुते नृषह्ये अनुक्षत्रमनुसहोय जत्रेन्द्र देवे विरणुते नृषह्ये आयस्मिन् सप्तवासवा आयस्मिन् सप्तवासवा आयस्मिन् सप्तवासवा तिष्ठन्ति स्वारुहो यथा तिष्ठन्ति स्वारुहो यथा तिष्ठन्ति स्वारुहो यथा आयस्मिन् सप्तवासवास्तिष्ठन्ति स्वारुहो यथा आयस्मिन् सप्तवासवास्तिष्ठन्ति स्वारुहो यथा आयस्मिन् सप्तवासवास्तिष्ठन्ति स्वारुहो यथा ऋषिरिह दीर्घश्रुतम ऋषिरिह दीर्घश्रुतम ऋषिरिह दीर्घश्रुतम इन्द्रस्य घर्मो अतिथिः इन्द्रस्य घर्मो अतिथिः इन्द्रस्य घर्मो अतिथिः ऋषिरिह दीर्घश्रुतम इन्द्रस्य घर्मो अतिथिः ऋषिरिह दीर्घश्रुतम इन्द्रस्य घर्मो अतिथिः ऋषिरिह दीर्घश्रुतम इन्द्रस्य घर्मो अतिथिः आमासु पक्वमैरय आमासु पक्वमैरय आमासु पक्वमैरय आसूर्यगुं रोहयो दिवि आसूर्यगुं रोहयो दिवि आसूर्यगुं रोहयो दिवि आमासु पक्वमैरय आसूर्यगुं रोहयो दिवि आमासु पक्वमैरय आसूर्यगुं रोहयो दिवि आमासु पक्वमैरय आसूर्यगुं रोहयो दिवि घर्मन्न सामन्तपतासु घर्मन्न सामन्तपतासु घर्मन्न सामन्तपतासु वृत्तिभिर्जुष्टम् वृष्टिभिर्जुष्टम् वृष्टिभिर्जुष्टम् गिर्वणसे गिरः गिर्वणसे गिरः गिर्वणसे गिरः घर्मन्न सामन्तपतासु वृत्तिभिर्जुष्टम् गिर्वणसे गिरः घर्मन्न सामन्तपतासु वृष्टिभिर्जुष्टम् गिर्वणसे गिरः घर्मन्न सामन्तपतासु
वृष्टिभिर्जुष्टं गिर्वणसे गिरः इन्द्रमिद्गाथिनो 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 बृहदिन्द्रमर्केभिरर्किणः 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 इन्द्रमिद्गाथिनो बृहदिन्द्रमर्केभिरर्किणः इन्द्रमिद्गाथिनो बृहदिन्द्रमर्केभिरर्किणः इन्द्रमिद्गाथिनो बृहदिन्द्रमर्केभिरर्किणः इन्द्रं वाणीरनुषत इन्द्रं वाणीरनुषत इन्द्रं वाणीरनुषत गायन्ति त्वा गायन्ति त्वा गायन्ति त्वा गायत्रिनोर् गायत्रिणोर्गायत्रिणोर् चन्त्यर्कमर्किणः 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 गायन्ति त्वा गायत्रिनोर्चन्त्यर्कमर्किणः गायन्ति त्वा गायत्रिणोर्चन्त्यर्कमर्किणः गायन्ति त्वा गायत्रिणोर्चन्त्यर्कमर्किणः ब्रह्माणस्त्वा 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 शतक्रतवुद्वगुं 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 शमिवयेमिरे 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 ब्रह्माणस्त्वा शतक्रतवुद्वगुं शमिवयेमिरे ब्रह्माणस्त्वा शतक्रतवुद्वगुं शमिवयेमिरे ब्रह्माणस्त्वा शतक्रतवुद्वगुं शमिवयेमिरे अगुं होमुचे अगुं होमुचे अगुं होमुचे प्रभरे मामनीषा प्रभरे मामनीषा प्रभरे मामनीषा मोषिष्ठ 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 दावन्ने सुमतिं गृह्णानाः दावन्ने सुमतिं गृह्णानाः दावन्ने सुमतिं गृह्णानाः अगुं होमुचे प्रभरे मामनीषा मोषिष्ठ दावन्ने सुमतिं गृह्णानाः अगुं होमुचे प्रभरे मामनीषा मोषिष्ठ दावन्ने सुमतिं गृह्णानाः अगुं होमुचे प्रभरे मामनीषा मोषिष्ठ दावन्ने सुमतिं गृह्णानाः इदमिन्द्र प्रतिहव्यं गृभाय इदमिन्द्र प्रतिहव्यं गृभाय इदमिन्द्र प्रतिहव्यं गृभाय सत्याः सन्तो यजमानस्य कामाः सत्याः सन्तो यजमानस्य कामाः सत्याः सन्तो यजमानस्य कामाः इदमिन्द्र प्रतिहव्यं गृभाय सत्याः सन्तो यजमानस्य कामाः इदमिन्द्र प्रतिहव्यं गृभाय
सत्याः सन्तु यजमानस्य कामाः इदमिन्द्रप्रतिहव्यङ्गृभाय सत्याः सन्तु यजमानस्य कामाः विवेशयन्मा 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 धिषणा जजानस्तवै धिषणा जजानस्तवै धिषणा जजानस्तवै पुरापार्यादिन्द्र मन्नः पुरापार्यादिन्द्रमन्नः पुरापार्यादिन्द्रमन्नः विवेशयन्मा धिषणां जजानस्तवै पुरापार्यादिन्द्र मन्नः विवेशयन्मा धिषणा जजानस्तवै पुरापार्यादिन्द्रमन्नः विवेशयन्मा धिषणा जजानस्तवै पुरापार्यादिन्द्रमन्नः अगुंहसो यत्र पीपरद्यथानो अगुंहसो यत्र पीपरद्यथानो अगुंहसो यत्र पीपरद्यथानो नावीव यान्त मुभये हवन्ते नावेव यान्त मुभये हवन्ते नावेव यान्त मुभये हवन्ते अगुंहसो यत्र पीपरद्यथानो नावीव यान्त मुभये हवन्ते अगुंहसो यत्र पीपरद्यथानो नावेव यान्त मुभये हवन्ते अगुंहसो यत्र पीपरद्यथानो नावेव यान्त मुभये हवन्ते प्रसम्राजम् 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 प्रथममध्वराणामगुम् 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 होमुचं वृषभं यज्ञियानां होमुचं वृषभं यज्ञियानां होमुचं वृषभं यज्ञियानां प्रसम्राजं प्रथममध्वराणामगुम् होमुचं वृषभं यज्ञियानां प्रसम्राजं प्रथममध्वराणामगुम् होमुचं वृषभं यज्ञियानां प्रसम्राजं प्रथममध्वराणामगुम् होमुचं वृषभं यज्ञियानाम् अपान्नपातमश्विना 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 हयन्तमस्मिन्नर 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 इन्द्रियं दत्तमोजः इन्द्रियं दत्तमोजः इन्द्रियं दत्तमोजः अपान्नपातमश्विना हयन्तमस्मिन्नर इन्द्रियं दत्तमोजः अपान्नपातमश्विना हयन्तमस्मिन्नर इन्द्रियं दत्तमोजः अपान्नपातमश्विना हयन्तमस्मिन्नर
अस्मिन्नर इन्द्रियं दत्तमोजः विन इन्द्रमृदो जहि विन इन्द्रमृदो जहि विन इन्द्रमृदो जहि नीचायच्छ पृथन् यतः नीचायच्छ पृथन् यतः नीचायच्छ पृथन् यतः विन इन्द्रमृदो जहि नीचायच्छ पृथन् यतः विन इन्द्रमृदो जहि नीचायच्छ पृथन् यतः विन इन्द्रमृदो जहि नीचायच्छ पृथन् यतः अधस्पदं तमीम् अधस्पदं तमीम् अधस्पदं तमीम् कृधियो अस्मागुम् कृधियो अस्मागुम् कृधियो अस्मागुम् अभिदासति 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 अधस्पदं तमीम् कृधियो अस्मागुम् अभिदासति अधस्पदं तमीम् कृधियो अस्मागुम् अभिदासति अधस्पदं तमीम् कृधियो अस्मागुम् अभिदासति इन्द्रक्षत्र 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 मभिवाममोजो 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 जायथा वृषभ जायथा वृषभ जायता वृषभ चर्षणीनां चर्षणीनां चर्षणीनाम् इन्द्रक्षत्रमभिवाममोजो जायथा वृषभचर्षणीनाम् इन्द्रक्षत्रमभिवाममोजो जायथा वृषभचर्षणीनाम् इन्द्रक्षत्रमभिवाममोजो जायथा वृषभचर्षणीनाम् अपानुदो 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 जनममित्र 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 यन्तमुरुं देवेभ्यो यन्तमुरुं देवेभ्यो यन्तमुरुं देवेभ्यो अकृणोरुलोकम् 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 अपानुदो जनममित्रयन्त मुरुं देवेभ्यो अकृणोरुलोकम् अपानुदो जनममित्रयन्तमुरुं देवेभ्यो अकृणोरुलोकम् अपानुदो जनममित्रयन्तमुरुं देवेभ्यो अकृणोरुलोकम् मृगो न भीमः कुचरो मृगो न भीमः कुचरो मृगो न भीमः कुचरो गिरिष्टा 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 परावत आजगाम परस्याः परावत आजगामा परस्याः परावत आजगामा परस्याः मृगो न भीमः कुचरो गिरिष्टाः परावत आजगाम परस्याः मृगो न भीमः कुचरो गिरिष्टाः परावत आजगामा परस्याः मृगो न भीमः कुचरो गिरिष्टाः परावत आजगामा
परस्याः सृकगुं सगुंशाय सृकगुं सगुंशाय सृकगुं सगुंशाय पविमिन्द्रतिग्मम् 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 विशत्रून्ता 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 दिवि मृदोऽनुदस्व दिवि मृदोऽनुदस्व दिवि मृदोऽनुदस्व सृकगुं सगुंशाय पविमिन्द्रतिग्मम् विशत्रून्ता दिवि मृदोऽनुदस्व सृकगुं सगुंशाय पविमिन्द्रतिग्मम् विशत्रून्ता दिवि मृदोऽनुदस्व सृकगुं सगुंशाय पविमिन्द्रतिग्मम् विशत्रून्ता दिवि मृदोऽनुदस्व विशत्रून् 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 विमृदोऽनुदवी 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 वृत्रस्य अनूरुज वृत्रस्य अनूरुज वृत्रस्य अनूरुज विशत्रून् विशत्रून् विमृदोऽनुदवी वृत्रस्य अनूरुज विशत्रून् विमृदोऽनुदवी वृत्रस्य अनूरुज विशत्रून् विमृदोऽनुदवी वृत्रस्य अनूरुज विमन्युमिन्द्रभा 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 मितो मित्रस्याभिदासतः मितो मित्रस्याभिदासतः मितो मित्रस्याभिदासतः विमन्युमिन्द्रभा मितो मित्रस्याभिदासतः विमन्युमिन्द्रभा मितो मित्रस्याभिदासतः विमन्युमिन्द्रभा मितो मित्रस्याभिदासतः त्रातारमिन्द्रमवितारमिन्द्रगुम् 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 हवे हवे सुहवगुम् हवे हवे सुहवगुम् हवे हवे सुहवगुम् शूरमिन्द्रम् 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 त्रातारमिन्द्रमवितारमिन्द्रगुम् हवे हवे सुहवगुं शूरमिन्द्रम् त्रातारमिन्द्रमवितारमिन्द्रगुम् हवे हवे सुहवगुं शूरमिन्द्रम् त्रातारमिन्द्रमवितारमिन्द्रगुम् हवे हवे सुहवगुं शूरमिन्द्रम् हुवेनुशक्रम् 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 पुरुहूतमिन्द्रगस्वस्तिनो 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 मघवा धात्विन्द्रः मघवा धात्विन्द्रः मघवा धात्विन्द्रः हुवेनु
हुवेनुशक्रं पुरुहूतमिन्द्रग् स्वस्ति नो मघवा दात्विन्द्रः हुवेनुशक्रं पुरुहूतमिन्द्रग् स्वस्ति नो मघवा धात्विन्द्रः हुवेनुशक्रं पुरुहूतमिन्द्रग् स्वस्ति नो मघवा धात्विन्द्रः माते अस्यागुं माते अस्यागुं माते अस्यागुं सहसा वन्न सहसा वन् परिष्ठा वगाय भूमहरिवपरादै परिष्टा वधाय भूमहरिवः परादै परिष्टा वधाय भूमहरिवः परादै माते अस्यागुं सहसा वन्न परिष्ठा वगाय भूमहरिवपरादै माते अस्यागुं सहसा वन् परिष्टा वधाय भूमहरिवः परादै माते अस्यागुं सहसा वन् परिष्टा वगाय भूमहरिवः परादै त्रायस्वनो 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 वृकेभिर्वरुथै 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 तव प्रियासः सूरिषु स्याम स्तव प्रियासः सूरिषु स्याम स्तव प्रियासः सूरिषु स्याम त्रायस्वनो वृकेभिर्वरुथैस्तव प्रियासः सूरिषु स्याम त्रायस्वनो वृकेभिर्वरुथैस्तव प्रियासः सूरिषु स्याम त्रायस्वनो वृकेभिर्वरुथैस्तव प्रियासः सूरिषु स्याम अनवस्ते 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 रथमश्वाय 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 तक्षन्त्वष्टा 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 वज्रं पुरुहूत द्युमन्तं वज्रं पुरुहूत द्युमन्तम् वज्रं पुरुहूत द्युमन्तम् अनवस्ते रथमश्वाय तक्षन्त्वष्टा वज्रं पुरुहूत द्युमन्तम् अनवस्ते रथमश्वाय तक्षन्त्वष्टा वज्रं पुरुहूत द्युमन्तम् अनवस्ते रथमश्वाय तक्षन्त्वष्टा वज्रं पुरुहूत द्युमन्तम् ब्रह्माण इन्द्रं ब्रह्माण इन्द्रं ब्रह्माण इन्द्रं महयन्तो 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 अर्कैर्वर्धयन् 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 नः ये हन्तवावु नः ये हन्तवावु नः ये हन्तवावु ब्रह्माण इन्द्रं महयन्तो अर्कैर्वर्धयन्नः ये हन्तवावु ब्रह्माण इन्द्रं महयन्तो अर्कैर्वर्धयन्नः ये हन्तवावु ब्रह्माण इन्द्रं
महयन्तो अर्कैर्वर्धयन्नः ये हन्तवाहु वृष्णीयत्ते वृष्णेयत्ते वृष्णेयत्ते वृषणो अर्कमर्चा वृषणो अर्कमर्चा वृषणो अर्कमर्चा निन्द्रग्रावाणो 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 अदितिः सजोषाः अदितिः सजोषाः अदितिः सजोषाः वृष्णीयत्ते वृषणो अर्कमर्चा निन्द्रग्रावाणो अदितिः सजोषाः वृष्णेयत्ते वृषणो अर्कमर्चा निन्द्रग्रावाणो अदितिः सजोषाः वृष्णेयत्ते वृषणो अर्कमर्चा निन्द्रग्रावाणो अदितिः सजोषाः अनश्वासो ये अनश्वासो ये अनश्वासो ये पवयोरथा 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 इन्द्रेषिता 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 अभ्यवर्तं तदस्यून् अभ्यवर्तं तदस्यून् अभ्यवर्तं तदस्यून् अनश्वासो ये पवयोरथा इन्द्रेषिता अभ्यवर्तं तदस्यून् अनश्वासो ये पवयोरथा इन्द्रेषिता अभ्यवर्तं तदस्यून् अनश्वासो ये पवयोरथा इन्द्रेषिता अभ्यवर्तं तदस्यून् यत इन्द्रभयामहे यत इन्द्रभयामहे यत इन्द्रभयामहे ततो नो अभयं कृधि ततो नो अभयं कृधि ततो नो अभयं कृधि यत इन्द्रभयामहे ततो नो अभयं कृधि यत इन्द्रभयामहे ततो नो अभयं कृधि यत इन्द्रभयामहे ततो नो अभयं कृधि मघवन् चग्दि तव तन्न ऊतये मघवन् छग्दि तव तन्न ऊतये मघवन् छग्दि तव तन्न ऊतये विद्विषो विमृदो जहि विद्विषो विमृदो जहि विद्विषो विमृदो जहि मघवन् चग्दि तव तन्न ऊतये विद्विषो विमृदो जहि मघवन् छग्दि तव तन्न ऊतये विद्विषो विमृदो जहि मघवन् छग्दि तव तन्न ऊतये विद्विषो विमृदो जहि स्वस्थिदा विशस्पतिर्वृत्रः स्वस्तिदा विशस्पतिर्वृत्रः स्वस्तिदा विशस्पतिर्वृत्रः विमृदो वशी विमृदो वशी विमृदो वशी स्वस्थिदा विशस्पतिर्वृत्रः विमृदो वशी स्वस्तिदा विशस्पतिर्वृत्रः
विमृदो वशी स्वस्तिदा बृहस्पतिर्वृत्रः विमृदो वशी वृषेन्द्रः पुरयेतु नः वृषेन्द्रः पुरयेतु नः वृषेन्द्रः पुरयेतु नः स्वस्तिदा अभयङ्करः स्वस्तिदा अभयङ्करः स्वस्तिदा अभयङ्करः वृषेन्द्रः पुरयेतु न स्वस्तिदा अभयङ्करः वृषेन्द्रः पुरयेतु न स्वस्तिदा अभयङ्करः वृषेन्द्रः पुरयेतु न स्वस्तिदा अभयङ्करः महागुम्इन्द्रो महागुम्इन्द्रो वज्रबाहुः षोडशी वज्रबाहुः षोडशी वज्रबाहुः षोडशी शर्म यच्छतु शर्म यच्छतु शर्म यच्छतु महागुम्इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु महागुम्इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु महागुम्इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु स्वस्ति नो मघवा करोतु स्वस्ति नो मघवा करोतु स्वस्ति नो मघवा करोतु अन्तु पाप्मानयोऽस्मान् द्वेष्टि हन्तु पाप्मानयोऽस्मान् द्वेष्टि हन्तु पाप्मानयोऽस्मान् द्वेष्टि स्वस्ति नो मघवा करोतु हन्तु पाप्मानयोऽस्मान् द्वेष्टि स्वस्ति नो मघवा करोतु हन्तु पाप्मानयोऽस्मान् द्वेष्टि स्वस्ति नो मघवा करोतु हन्तु पाप्मानयोऽस्मान् द्वेष्टि सजोषा इन्द्र सजोषा इन्द्र सजोषा इन्द्र सगणो मरुद्भिः सोमम् सगणो मरुद्भिः सोमम् सगणो मरुद्भिः सोमम् पिबवृत्रहञ्चूर विद्वान् पिबवृत्रहञ्चूर विद्वान् पिबवृत्रहञ्चूर विद्वान् सजोषा इन्द्र सगणो मरुद्भिः सोमं पिबवृत्रहञ्चूर विद्वान् सजोषा इन्द्र सगणो मरुद्भिः सोमम् पिबवृत्रहञ्चूर विद्वान् सजोषा इन्द्र सगणो मरुद्भिः सोमम् पिबवृत्रहञ्चूर विद्वान् जहि शत्रुघ्नं जहि शत्रुघ्नं जहि शत्रुघ्नं रपमृदोऽनुदस्वाथा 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 भयं कृणुहि विश्वतो नः भयं कृणुहि विश्वतो नः भयं कृणुहि विश्वतो नः जहि शत्रुघ्नं जहि शत्रुघ्नं जहि शत्रुघ्नं रपमृदोऽनुदस्वाथा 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 भयं कृणुहि विश्वतो नः भयं कृणुहि विश्वतो नः
भयं कृणु हि विश्वतो नः जहि शत्रुगुं रपमृदोऽनुदस्वाथ भयं कृणु हि विश्वतो नः जहि शत्रुगुं रपमृदोऽनुदस्वाथ भयं कृणु हि विश्वतो नः जहि शत्रुगुं रपमृदोऽनुदस्वाथ भयं कृणु हि विश्वतो नः